स्वस्ति न इंद्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु प्रखदस्वामरुतः वृष्णिमातरः शुभं जावानो विदधे सुजग्मायाः अग्निर्जिह्वा मनवः सूरचक्षसो विश्वेनो देवा अवसागमनिः भद्रां कर्णेभिः शृणुयाम देवा भद्रां पक्षेम कविर्यजद्राः स्थिरैरङ्गैस्पृष्टवाग्भूषस्तनो भिर्मसेमहि देवहितं यदायु ततमिन्न शरदो हन्ति देवाः यद्राः नश्चक्राः जरसन्तनूनां महाद्योः शान्तिरन्तरिक्षगोम शान्ति पृथिवी शान्तिरापः शान्तिरोगदयः शान्ति वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगोम शान्तिः शान्तिरेव शान्ति श्यामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः ओं पयः पृथिव्यां पय ओषधीषु पयो दिव्यन्तरिक्षे पयोधाः पयस्वती प्रतिशः सन्तु मह्यं मृत्युञ्जय महादेव त्राहि माम शरणागतां जन्ममृत्युजराव्याधिपीडितं कर्मबन्धने तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् मङ्गलं भगवान् शम्भु मङ्गलं वृषभध्वज मङ्गलं पार्वतीनाथ मङ्गलाय स्तनोहर ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मुर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात् सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालं ओमकारम् अमलेश्वरं परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं घुस्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति। ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय।